शब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थैः परिभ्रमंस्तत्र न विन्दतेऽर्थान् मायामये वासनया शयानः। अतः कविर्नाम सुयावदर्थः स्यादप्रमत्तो व्यवसायबुद्धिः सिद्धेन्यतार्थे नयते तत्तत्परिश्रमं तत्र समीक्षमाणः। भागवते शुकः ब्रह्मरातः एवं सर्वानपि पंडितान् पामरान् साधकान् उपदेदिशीति। शब्दस्य ब्रह्मणः एषः पन्थाः। एषः हरिः सर्वस्यापि शब्दब्रह्मणः वेदादि शब्दराशेः पन्थाः मुख्यविषयः। अतः ज्ञानी सर्वदा अपि हरिमेव सर्वशब्दैः ध्यायेत्। यदि सर्वेपि शब्दाः भगवन्तमेव वर्णयन्ते, साधकश्च सर्वैः अपि शब्दैः भगवन्तमेव यदा ज्ञायात् तदा कथं लोकव्यवहारः घटते इति कश्चन प्रश्नः अत्र उद्भवेत् नूनम्। तस्यापि उत्तरम् एवमेव शुकः कथयति। ज्ञानी अपि साधकः कदाचित् लोकव्यवहारार्थं विष्णुवाचकानेव शब्दान् अन्येषु देवेषु अन्येषु लौकिकेषु पदार्थेषु वा प्रयुञ्जीत। तथा च आत्मनः परेषामपि लोकयात्रा लोकप्रयोजनं सिद्ध्यति। तादृशप्रयोजनसिद्ध्यनन्तरं पुनः सः सर्वनामभिः भगवन्तमेव ज्ञेयात्। शरीरयात्रार्थं येषां शब्दानाम् अन्येषु लौकिकेषु पदार्थेषु प्रयोगः विधीयते, तेन प्रयोगेन मनोजयस्य बाधा नूनं न भवति। परन्तु इतरार्थस्मरणकालेऽपि लौकिकपदार्थस्मरणकालेऽपि हरिविषयकत्व अनुसन्धानम् आवश्यकम्। एवं च सः साधकः व्यवसायबुद्धिः भवेत्। निश्चिततत्त्वज्ञानः भवेत्। सर्वनाम्नां हरिविषयकत्वे निश्चितां बुद्धिं सः सर्वदा प्राप्नुयादित्यर्थः। यदा कदाचित् अयं साधकः इतरपदार्थान् लौकिकान् न स्मरति, तदा अपि लोकयात्रा रूपं शरीरयात्रा रूपं वा प्रयोजनं यदि स्वतः सिद्ध्यति तर्हि अयं साधकः तेषां लौकिकानां पदार्थानां स्मरणे नैव यतेत। केवलं यदा लौकिकपदार्थानां स्मरणेन विना शरीरयात्रा वा लोकप्रयोजनं वा नैव सिद्ध्येत, तर्ह्येव अयं ज्ञानी
मार्गान्तरम् अपश्यन् तान् लौकिकान् पदार्थान् स्मरेत्। भगवद्वाचकानेव शब्दान् तेषु लौकिकेषु पदार्थेषु प्रयुञ्जीत च। तत्र लौकिकानां पदार्थानां स्मरणे कश्चन महान् परिश्रमोऽपि विद्यते इति साधकः सर्वदा समीक्षेत। भगवद्वाचकैः शब्दैः लौकिकपदार्थानां स्मरणे कृते अपि कामनापूर्तिः न भवति। अतः तस्य साधकस्य परिश्रमः, मनःक्लेशः, कायक्लेशश्च नूनं भवतः। लौकिकविषयेषु वर्तमानम् एतादृशं परिश्रमं सदा मनसि सः चिन्तयेच्च सर्वान् शब्दान् भगवद्वाचकानिति। भागवत तात्पर्ये अपि भगवान् तात्पर्यकारः आनन्दतीर्थमुनिः ब्रह्माण्डपुराणस्य श्लोकमेनम् उद्धरति। सर्वनामायतो विष्णुः तदन्यार्थान् न तु स्मरेत्, स्मरंस्तु यावदर्थः स्यात्, अन्यथा स्वात्मः स्मृतः इति। येन कारणेन विष्णुः सर्वनाम, अतः तदन्यान् अर्थान् देवान् लौकिकान् पदार्थान् वा नैव स्मरेत् ज्ञानी। परन्तु अन्यपदार्थानां स्मरणं यदा अत्यन्तम् आवश्यकमिति सम्भाव्यते तदा यावता स्मरणेन कृतेन लौकिकप्रयोजनं लभ्यते तावदेव लौकिकपदार्थस्मरणं कर्तव्यम्। प्रयोजनसिद्ध्यनन्तरं तु लौकिकपदार्थानां स्मरणं भगवद्वाचकानां शब्दानां तेषु प्रयोगं च सः नूनं जह्यादेव, अन्यथा स्वात्मः भवेत् इति ब्रह्माण्डपुराणं जागरयति सर्वान् अस्मान्। आत्महानिः भवति इति तस्य अर्थः। मनोनिग्रहस्तु असाध्यो भवति लौकिकपदार्थस्मरणे रतानां पुरुषाणाम्। अपि च भगवद्वाचकस्य सर्वस्य शब्दसमूहस्य लौकिकपदार्थेषु नयनात् अयं पुरुषः नरकमपि भजते। वयं तु पामराः जीवनयात्रार्थम् आवश्यकम् अन्यपदार्थचिन्तनं कृत्वा उदरम् आपूर्य समाहितमानसाः न भवेम। परन्तु केवलं जिह्वाचापल्येन प्रेरिताः अन्येषां पुरुषाणां पदार्थानां च स्मरणे प्रशंसने बुद्धिं वाचं च विनियोजयामः। कदाचित् परनिन्दनेऽपि। तथा च अस्माकं मनोदयः दूरे तिष्ठतु नाम सर्वाण्यपि ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि च लौकिकार्थविनियोजन कारणेन बाध्यन्ते। सर्वेन्द्रियाणां जरयन्ति तेजः, सर्वैरस्माभिः
अनुभूयमानाः भोगाः प्रयुज्यमानाः शब्दाश्च सर्वेषां ज्ञानेन्द्रियाणां कर्मेन्द्रियाणां च शक्तिं जरयन्ते। अतः जराग्रस्त सर्वेन्द्रियाः पीडित देहाश्च वयं बाल्ये यौवने वार्धक्ये मरणकाले अपि च भगवन्तं स्मर्तुं न प्रभवामः। अतएव खलु भागवते एव उद्धवं बोधयति भगवान् कृष्णः, वाचं यच्छ मनो यच्छ प्राणं यच्छ इन्द्रियाणि च आत्मानम् आत्मना यच्छ न भूयः कल्पसे अध्वने। हे उद्धव, तव वाचं मनः प्राणं सर्वाण्यपि इन्द्रियाणि किं पुनः आत्मानमेव मह्यं भगवते यच्छ समर्पय। एवं च न पुनः अध्वने संसार मार्गाय त्वं न कल्पसे नैव आगच्छसि इति। अवश्यम् अनुस्रियेत अयम् उपदेशः शुकस्य ब्रह्मरातस्य भगवतश्च सर्वैरस्माभिः।